अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। केन्द्रीय मन्त्री अमित शाहः अद्य तमिलनाडु प्रवासे मदुरै नगरे भाजपा इत्येतस्य दलस्य केन्द्रीय समितेः उपवेशनस्य अध्यक्षतां कर्तुं सिद्धः। अग्रिमवर्षस्य विधानसभा निर्वाचनमाधृत्य रणनीतिपरं भवेत् मन्थनं तत्र। केन्द्रीय मन्त्री पीयूष गोयलः नवदिल्ल्यां ब्रिटेनदेशस्य विदेशमन्त्रिणं डेविड लैमी इत्येतं सम्मिलितवान्। द्वयोः मिथः भारत ब्रिटेन मुक्तवाणिज्यगतसहमतेः परं विभिन्नक्षेत्रेषु सहयोगसंवर्धनार्थम् अवसरसर्जनाश्रितः संवादः जातः। असमराज्ये जलविप्लवदुस्थित्यां कथञ्चित् जायते परिष्कारः। तत्रत्य 12 जनपदानां 3 लक्षाधिकाः जनाः साम्प्रतमपि सन्ति जलविप्लवदुष्प्रभाविताः। अपरत्र सिक्किमराज्ये साहाय्योद्धारकार्यानुष्ठानं प्रवर्तमानम्। डोनाल्ड ट्रम्प एलन मस्क इत्येतयोः मिथः भृशं संघर्षः अनुमीयमानः। संयुक्तराज्यामेरिकीयः राष्ट्रपतिः एतन्मध्ये उक्तवान् मस्क इत्येतेन सह जातः सम्बन्धविच्छेदः तस्मै कश्चिदपि आर्थिकम् अनुदानं न दद्यात् इति तत्पक्षतः कठोरतर्जना अपि। अथ संयुक्तराज्यामेरिकादेशस्य टेनिस् क्रीडिका कोको गॉफ इत्येषा फ्रेंच ओपन इत्येतस्याः प्रथितप्रतियोगितायाः महिलैकलवर्गीया नवा विजेत्री। अद्य तावत् पुरुषैकलवर्गस्य निर्णायके द्वन्द्वे यानिक सिनर इत्येषः गतविजेतुः कार्लोस अल्कराज इत्येतस्य भजेत् साम्मुख्यम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अवसंरचनाधृतं वैश्विकं सम्मेलनं समबोधयत्। वैश्विकं तापवर्धनं ऋतुगतपरिवर्तनविहितां क्षतिं च आलक्ष्य प्रधानमन्त्री तटीयक्षेत्रेषु द्वीपेषु लघुद्वीपीयविकासशीलदेशेषु च विशिष्य अवधानार्थं सर्वान् अध्यर्थितवान्। असौ आपद्गतं दुष्प्रभावं न्यूनीकर्तुं प्रारम्भिकस्तरीयायाः सञ्चेतनापरायाः प्रणाल्याः अथ सर्वविधसमन्वयस्य च सबलीकरणार्थमपि दृढं ख्यापितवान्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रधानसचिवः आपदारोध्यवसंरचनासङ्घटनस्य सहाध्यक्षः च डॉक्टर पी.के. मिश्रः आपदारोध्यवसंरचनासङ्घस्य सदस्यभूतानां देशानां सङ्घटनानां च अनेकेषां प्रतिनिधिभिः सह संवादं साधितवान्। आपदारोध्यवसंरचनासङ्घटनस्य नूतनसदस्यत्वेन अफ्रीकीयसङ्घायोगस्य स्वागतं विदधता तेन सहर्षमत्र उक्तं यद् आहत्य प्रामुख्येन 54 संख्याकाः देशाः आपदारोध्यवसंरचनासङ्घटने सम्मिलिताः सन्ति। अथ सर्वे सदस्याः पारस्परिकसहयोगार्थं साहमत्यमपि प्रकटितवन्तः इति। विदेशमन्त्री डॉक्टर एस जयशंकरः नवदिल्ल्यां ब्रिटेनदेशस्य विदेशमन्त्रिणं डेविड लैमी इत्येतं सम्मिलितवान्। डेविड लैमी इत्यसौ प्रतिनिधिमण्डलेन सह भारतप्रवासे आगतः अस्ति। उभयोः विदेशमन्त्रिणोः सम्मेलनक्रमे डॉक्टर एस जयशंकरः प्रोक्तवान् यत् आतङ्कवादविरुद्धं शून्यसहिष्णुतान्विता नीतिः भारतस्य अस्ति। अथ वयं दृढं विश्वसिमः यदस्मदीयाः सहयोगिनः अपि एतत् दृढतया अवगच्छेयुः इति। तेन पहलगामातङ्क्याक्रमणम् अभिलक्ष्य ब्रिटेनदेशपक्षतः विहितायै भर्त्सनायै किं वा आतङ्कवादविरुद्धं भारतस्य समर्थनाय च आभारभावः अभिव्यक्तः। तावद् अनतिचिरमेव भारत ब्रिटेन मुक्तवाणिज्यगतसहमतिः वस्तुतः अतीव माहात्म्यसमन्विता इत्यपि डॉक्टर एस जयशंकरेण प्रतिपादितम्। The recent conclusion of the India-UK FTA and the Double Contribution Convention is truly a milestone. It will not only propel our two-way trade and investment, but will also have a positive effect on other strategic aspects of our bilateral ties. It would also contribute to the strengthening of supply and value chains. केन्द्रीय गृहमन्त्री अमित शाहः अद्य तमिलनाडु प्रवासे मदुरै नगरे भाजपा इत्येतस्य दलस्य केन्द्रीय समितेः उपवेशनस्य अध्यक्षतां कुर्यात्।
अग्रिमवर्षस्य विधानसभानिर्वाचनम् आधृत्य तत्र रणनीतिपरं मन्थनं भवेत् इति अवधातव्यतथ्यम्। केन्द्रीय गृहमंत्री दिल्ल्यां नक्सलवादं विरुध्य साम्प्रतिके कालखण्डे अनुष्ठितेषु अभियानेषु महत्वपूर्णकार्यजातं निभालितवन्तम् अधिकारिवर्गं सम्मिल्य एतेषाम् अभियानानाम् अवाप्ताम् ऐतिहासिकसफलताम् अभिलक्ष्य तं अधिकारिणं वर्धापितवान्। गृहमन्त्री उक्तवान् यत् नक्सलवादिनां विरुद्धम् अनुष्ठितेषु अभियानेषु स्वपराक्रमेण सफलतार्जकैः सैनिकैः समं मन्त्रणां विधातुम् अपि अहम् उत्सुकः अस्मि। अतः शीघ्रमेव छत्तीसगढ़ राज्यम् आगत्य तान् सैनिकान् मेलिष्यामि। असौ प्रतिपादितवान् यत् मोदी प्रशासनं भारतं नक्सलवादमुक्तं विधातुं सर्वथा कृतसङ्कल्पमस्ति इति। एकादशे ब्रिक्स सम्बद्ध संसदीय मंचस्य सम्मेलने प्रतिभागितां विधाय भारतीयं प्रतिनिधिमण्डलं स्वदेशं समायातम्। ध्यातव्यमस्ति यत् एतस्मिन् वर्षे सम्मेलनमेतत् ब्राजीलदेशस्य ब्राजीलियानगर्याम् आयोजितम् अभवत्, यत्र सर्वे अपि 10 सदस्यभूताः देशाः अथ सहयोगी देशत्रयं च भागम् अगृह्णन्। भारतीय संसदीय प्रतिनिधिमण्डलस्य नेतृत्वं लोकसभाध्यक्षः ओम बिरला इत्यसौ विहितवान्। सम्मेलने तावत् कृत्रिमबुद्धिमत्तायाः वैश्विकवाणिज्यस्य आतङ्कवादस्य च विषये विशिष्य चर्चा जाता। तत्र भारतेन पुनः आतङ्कवादं प्रति शून्यसहिष्णुतायाः स्वनीत्यां बलं प्रदत्तम्। यदीयं समर्थनं च सर्वे अपि सदस्यदेशाः विहितवन्तः। ब्रिक्स देशों ने माना कि आतंकवाद के खिलाफ हमें सामूहिक लड़ाई लड़नी होगी। उन्होंने भारत में 22 अप्रैल को पहलगाम कश्मीर में हुई आतंकवादी घटना की निंदा की और साझे प्रयासों से मिलकर आतंकवाद के खिलाफ जीरो टॉलरेंस की नीति बनानी चाहिए। असम राज्ये जलविप्लवस्थितिः शनैः सामान्या जायमाना। जलविप्लवेन दुष्प्रभावित जनानां संख्या साम्प्रतम् अपचिता भूत्वा प्रायः 4.25 लक्षमिता जाता। जलविप्लवेन दुष्प्रभावितानां ग्रामाणां संख्या अपि न्यूनीभूय प्रायशः 96,200 यावत् समङ्किता। 54 संख्याकानि राजस्वमण्डलानि साम्प्रतमपि जलविप्लवसङ्कटे सन्ति इति सूच्यते। श्रीभूमिजनपदे सर्वाधिकाः 2 लक्षाधिक संख्याकाः जनाः अधुनापि दुष्प्रभाविताः आलक्ष्यन्ते। असम राज्ये तावत् अधुनापि 5 नद्यः सङ्कटचिह्नात् उपरि एव प्रवहन्ति। तत्र च जनानां सहायतार्थं साहाय्योद्धाराभियानानि द्रुतगत्या सम्पाद्यमानानि सन्ति। ऋतुविज्ञानविभागेन तावत् त्रिपुरा, मिजोरम, नागालैण्ड, मणिपुर राज्येषु वृष्ट्याधिक्यं सम्भाव्य पीतवर्णमयी जनसञ्चेतना प्रसारिता अस्ति। सिक्किम राज्ये जलविप्लव भूस्खलनयोः पश्चात् साहाय्योद्धारकार्याणि तत्र तीव्रगत्या प्रवर्धितानि सन्ति। एतस्मिन्नेव क्रमे भारतीयवायुसेनायाः MI-17 इति योद्धृविमानेन पाक्योङ्ग ग्रीनफील्ड विमानपत्तनस्थात्रात् चाटन क्षेत्रं यावत् 1300 किलोग्राम परिमिताः साहाय्यसामग्र्यः तत्र प्रापिताः। आयकरदातारः ये अपि नागरिकाः तेभ्यः प्रशासनपक्षतः नाम आयकर विभागतः आयकर प्रदानम् अभिलक्ष्य समयसंवर्धनसौविध्यं लभ्यमानमस्ति। आयकर विभागेन आयकर प्रदानार्थं पूर्वतः ख्यापितः अन्तिमः दिनाङ्कः जुलै मासस्य 31 दिनाङ्कतः साम्प्रतं सेप्टेम्बर् मासस्य 15 दिनाङ्कं यावत् अग्रे सारितः अस्ति। एवं प्रशासनपक्षतः प्रदीयमानं समयसंवर्धनसौविध्यम् एतत् जनेभ्यः अतीव सहायकं सिद्ध्येत् इति अवधेयम्। अचिरादेव नवदिल्ल्याः राष्ट्रीय स्वयंसेवक संघस्य कार्यालयभूते केशवकुञ्जे मराठा साम्राज्यस्य महनीयं शासकं परमवीरं च योद्धारम् आधृत्य लिखितस्य सुरुचिप्रकाशनेन च प्रकाशितस्य हिन्दवी स्वराज के संस्थापक छत्रपति शिवाजी इत्याख्यस्य पुस्तकस्य विमोचनम् अभवत्। तत्र केन्द्रीयमन्त्रिणं ज्योतिरादित्य सिन्धिया इत्येतं समेत्य अनेके गणमान्याः उपस्थिताः आसन्। विमोचिते हि पुस्तके शिवाजी महाराज सम्बद्धाः अनेकगाथाः वर्णिताः सन्ति इति अत्र अवधेयः अंशः। आगामि सप्ताहावधौ राजस्थान राज्यस्य विभिन्नेषु भागेषु ग्रीष्मार्द्रता शुष्कता अनुभूयमाना स्यात्। तत्र विविधस्थलेषु तापमाने 2-4 इत्येवं डिग्री सेल्सियस् मानं यावत् वृद्धिः जाता। इतोपि तापमानाङ्कने वृद्धिः स्यादेव। विशिष्टतया सीमावर्ती बीकानेर संभागस्य केषुचित् भागेषु अद्य प्रभृति जून मासस्य 11 दिनाङ्कं यावत् अधिकतमतापमानाङ्कनं 44 डिग्री सेल्सियस् इत्येवं स्यात् इति समाकल्यमानमस्ति। तत्र आगामिषु 3-4 दिवसेषु तीव्रगत्या धूलिभृतः वायुः प्रवहेत् इत्यपि ऋतुविज्ञानपक्षतः सम्भाव्यमानमस्ति।
वैदेशिक्यः वार्ताः। डोनाल्ड ट्रम्प एलन मस्क इत्येतयोः मिथः भृशं सङ्घर्षः अनुमीयमानः अस्ति। संयुक्तराज्य अमेरिकः राष्ट्रपतिः एतन्मध्ये उक्तवान् यत् मस्क इत्येतेन सह मम सम्बन्धविच्छेदः जातः, तस्मै कश्चिदपि आर्थिकम् अनुदानं न दद्यात् इति अपि तत्पक्षतः कठोरतर्जना प्रकाशिता अस्ति। संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ उद्घोषितवान् यत् असौ स्वमन्त्रिमण्डलीयैः अधिकारिभिः सह चीनदेशस्य प्रतिनिधिभूतान् मेलिष्यति। मेलनं च एतत् श्वः नाम सोमवासरे लण्डननगरे जायेत। एतस्य वर्षस्य द्वितीयायाः ग्रैंड स्लैम रूपेण ख्यातायाः फ्रेंच ओपन प्रतियोगितायाः महिलैकलवर्गस्य निर्णयः तत्र ह्यः जातः। तत्र जाते द्वन्द्वे निर्णायके संयुक्तराज्य अमेरिकादेशस्य कोको गॉफ इत्येषा बेलारूसदेशस्य एरिना सबालेंका इत्येतां पराजितवती। एतेन विजयेन सहैव कोको गॉफ इत्येषा स्वजीवनस्य प्रथमां फ्रेंच ओपन इत्येतत् प्रतियोगितापरां वैजयन्तीं समर्जितवती। अद्य तावत् फ्रेंच ओपन इत्येतस्यां प्रतियोगितायामेव पुरुषैकलवर्गस्य निर्णायके द्वन्द्वे यानिक सिनर इत्येषः गतविजेतुः कार्लोस अल्कराज इत्येतस्य सामुख्यं भजेत। यानिक सिनर कार्लोस अल्कराज इत्येतौ ऐषमः फ्रेंच ओपन प्रतियोगितायां कीर्तिमानमर्जयितुं तत्परौ स्तः। प्रियदर्शकाः, वार्तावली एतस्य संस्कृतसाप्ताहिककार्यक्रमस्य 95-400तमस्य अङ्कस्य ह्यस्तनं सायङ्कालिकमिव प्रसारणम् अस्मदीयवाहिन्याम् अर्थात् DD न्यूज़ इत्यत्र अद्य प्रातः 7:30 पुनरपि प्रदर्शितं स्यात्। तावत् पश्यन्तु एतदङ्कसम्बद्धमेव प्रचारचलच्चित्रम् एतत्। सयोगी यथवा पशुः तथैव चारुदेवशास्त्रिणां शब्दापशब्दविवेकः वाग्व्यवहार आदर्शः येषु दिनेषु जनार्दन हेगडेवर्याणां भाषापाकः शुद्धिकौमुदी इत्यादयः ग्रन्थाः सन्ति एव। आत्मनिर्भर भारते मम जीवनं सुविराजते। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।